श्रीगुरुभ्यो नमः। हरिः ओम्। ऐभो प्रियाः संस्कृताध्ययनशीलाः संस्कृतबान्धवाः, अद्यतनसंस्कृतपाठस्य आरम्भं प्रार्थनया कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतसम्भाषणावसरे विभक्तीनाम् उपयोगं कर्तुं वयं किञ्चित् ज्ञातवन्तः। प्राक्तनप्रस्तुतीकरणेषु प्रथमाविभक्तेः, द्वितीयाविभक्तेः, तृतीयाविभक्तेः, चतुर्थीविभक्तेः च उपयोगः कुत्र कुत्र भवति इति भवद्भिः किञ्चित् अध्ययनं कृतम्। अद्य विभक्तेरभ्यासः इत्याख्यायां मालिकायां वयं पञ्चमीविभक्तेः शब्दरूपाणि तथा पञ्चमीविभक्तिशब्दानाम् उपयोगं कुत्र कुत्र कर्तुं शक्यते इति जानीमः। तदादौ पञ्चमीविभक्तिरूपाणि कथं भवन्ति इति अत्र पश्यन्तु। अजन्तपुल्लिङ्गशब्दाः पञ्चमीविभक्तौ एवं भवन्ति। गजात् गजाभ्यां गजेभ्यः, कपेः कपिभ्यां कपिभ्यः, पशोः पशुभ्यां पशुभ्यः, पितुः पितृभ्यां पितृभ्यः, कर्तुः कर्तृभ्यां कर्तृभ्यः, रायः राभ्यां राभ्यः, सख्युः सखिभ्यां सखिभ्यः, गोः गोभ्यां गोभ्यः। ततः अजन्तस्त्रीलिङ्गरूपाणां परिचयं प्राप्नुमः। पञ्चमीविभक्तौ बालिकायाः बालिकाभ्यां बालिकाभ्यः, श्रुत्याः श्रुतिभ्यां श्रुतिभ्यः, नद्याः नदीभ्यां नदीभ्यः, लक्ष्म्याः लक्ष्मीभ्यां लक्ष्मीभ्यः, धेनोः धेनुभ्यां धेनुभ्यः, वध्वाः वधूभ्यां वधूभ्यः, मातुः मातृभ्यां मातृभ्यः, स्वसुः स्वसृभ्यां स्वसृभ्यः। सम्प्रति अजन्तनपुंसकलिङ्गशब्दानां रूपाणि वयं जानीमः। गृहात् गृहाभ्यां गृहेभ्यः, वारिणः वारिभ्यां वारिभ्यः, अस्थिनः अस्थिभ्याम् अस्थिभ्यः, मधुनः मधुभ्यां मधुभ्यः, धातुः धातृभ्यां धातृभ्यः, वस्तुनः वस्तुभ्यां वस्तुभ्यः। इदानीं पुल्लिङ्गसर्वनामशब्दाः कथं भवन्ति पञ्चमीविभक्तौ इति ज्ञास्यामः। तस्मात् ताभ्यां तेभ्यः, एतस्मात् एताभ्याम् एतेभ्यः, अमुष्मात् अमूभ्याम् अमीभ्यः, अस्मात् आभ्याम् एभ्यः, कस्मात् काभ्यां केभ्यः, सर्वस्मात् सर्वाभ्यां सर्वेभ्यः, त्वत् युवाभ्यां युष्मत्, मत् आवाभ्याम् अस्मत्। इदानीं स्त्रीलिङ्गसर्वनामशब्दानां रूपाणि जानीमः। पञ्चमीविभक्तौ तस्याः ताभ्यां ताभ्यः, एतस्याः एताभ्याम् एताभ्यः, अमुष्याः अमूभ्याम् अमूभ्यः, अस्याः आभ्याम् आभ्यः, कस्याः काभ्यां काभ्यः, सर्वस्याः सर्वाभ्यां सर्वाभ्यः, त्वत् युवाभ्यां युष्मत्, मत् आवाभ्याम् अस्मत्। ततः वयं नपुंसकलिङ्गसर्वनामशब्दानां रूपाणि जानीमः। तस्मात् ताभ्यां तेभ्यः, एतस्मात् एताभ्याम् एतेभ्यः, अमुष्मात् अमूभ्याम् अमीभ्यः, अस्मात् आभ्याम् एभ्यः, कस्मात् काभ्यां केभ्यः, सर्वस्मात् सर्वाभ्यां सर्वेभ्यः, त्वत् युवाभ्यां युष्मत्, मत् आवाभ्याम् अस्मत्। ततश्च हलन्तपुंलिङ्गशब्दाः कथं पञ्चमीविभक्तौ भवन्ति इत्यपि वयं जानीमः। भवतः भवद्भ्यां भवद्भ्यः, राज्ञः राजभ्यां राजभ्यः, प्राणिनः प्राणिभ्यां प्राणिभ्यः, यूनः युवभ्यां युवभ्यः, महतः महद्भ्यां महद्भ्यः,
तादृशः तादृग्भ्यां तादृग्भ्यः विदुषः विद्वद्भ्यां विद्वद्भ्यः वेधसः वेधोभ्यां वेधोभ्यः। सम्प्रति हलन्तस्त्रीलिङ्गशब्दाः कथं भवन्ति इत्यपि वयं जानीमः। दिवः द्युभ्यां द्युभ्यः, गिरः गीर्भ्यां गीर्भ्यः, वाचः वाग्भ्यां वाग्भ्यः, प्रावृडः प्रावृड्भ्यां प्रावृड्भ्यः, सरिदः सरिद्भ्यां सरिद्भ्यः, आशिषः आशीर्भ्याम् आशीर्भ्यः, आपदः आपद्भ्याम् आपद्भ्यः, सीम्नः सीमभ्यां सीमभ्यः। ततः वयं हलन्तनपुंसकलिङ्गशब्दानां परिचयमपि प्राप्नुमः पञ्चमी विभक्तौ। पश्यत, ब्रह्मणः ब्रह्मभ्यां ब्रह्मभ्यः, अह्नः अहोभ्याम् अहोभ्यः, जगतः जगद्भ्यां जगद्भ्यः, मनसः मनोभ्यां मनोभ्यः, हविषः हविर्भ्यां हविर्भ्यः, धनुषः धनुर्भ्यां धनुर्भ्यः। एवं शब्दानां पञ्चमविभक्तिरूपाणि वयं ज्ञातवन्तः। इदानीं पञ्चमविभक्तिरूपाणां प्रयोगः कुत्र भवति वाक्येषु, विशेषसन्दर्भेषु पञ्चमविभक्तिशब्दानां प्रयोगः कथं कर्तव्यः इत्यादि अनेकान् विचारान् वयम् अत्र ज्ञास्यामः। प्रप्रथमम् अयं नियमः अत्र स्मर्तव्यः। वाक्येषु अपादानकारकसंज्ञकं पदं पञ्चमी विभक्त्यन्तं भवेत्। सामान्यवाक्येषु अपादानकारकसंज्ञकं पदं पञ्चमी विभक्त्यन्तं भवति। यथा वृक्षात् पर्णं पतति, अत्र वृक्षशब्दस्य अपादानकारकत्वमस्ति, अतः पञ्चमी विभक्तौ प्रयुक्तः वृक्षशब्दः वृक्षात् इति। लतायाः पुष्पं पतितं, लता इति स्त्रीलिङ्गपदस्य पञ्चमी विभक्त्यन्तं रूपं लतायाः। लतायाः पुष्पं पतितं। गुरोः ज्ञानं प्राप्तवान्, अहं गुरुकुले अध्ययनं कृतवान्, तस्मात् गुरोः ज्ञानं प्राप्तवान्। अग्रिमम् उदाहरणं पश्यत, सः जनः विदेशेभ्यः आगतवान्। केभ्यः आगतवान्? सः विदेशेभ्यः आगतवान्। चोरः करिणः दन्तौ निष्कासितवान्। कश्चन चोरः गजात् करिणः दन्तौ निष्कासितवान्। स्वर्गात् च्युतः अभवत्, कश्चन राजा स्वर्गात् च्युतः अभवत्। अत्रापि स्वर्गात् इति पदं पञ्चमी विभक्तौ प्रयुक्तम्। अग्रिमं नियमं जानीमः। अत्र जुगुप्सते, विरमति, प्रमाद्यति, बिभेति, रक्षति, त्रायते, जायते, प्रभवति इत्येषां पदानां योगे पञ्चमी विभक्तिः भवेत् इति कश्चन नियमः। एतादृशानि विशिष्टानि पदानि यत्र वाक्येषु प्रयुज्यन्ते तदा अस्माभिः अयं विचारः स्मर्तव्यः। पञ्चमी विभक्तेः प्रयोगः भवति कुत्र इति उदाहरणानि दृष्ट्वा वयं जानीमः। सज्जनः पापात् जुगुप्सते, जुगुप्सते इति विशिष्टं पदं प्रयुक्तं वाक्ये। तत्सम्बद्धं पदं पापम् इति पदं, तत्र पञ्चविभक्तिः प्रयुक्ता पापात् इति। प्राज्ञः अधर्मात् विरमति, अधर्मात् इति पञ्चविभक्तेः प्रयोगः कृतः विरमति इति पदस्य कारणात्। लोभमोहितः धर्मात् प्रमाद्यति, प्रमाद्यति इति विशिष्टं पदं, तस्मात् धर्मशब्दस्य पञ्चमीविभक्तेः प्रयोगः। अग्रिमम् उदाहरणं पश्यत। बालकः चोरात् बिभेति, कस्मात् बिभेति? चोरात्, चोरस्य कारणात् तस्य भयं भवति, अतः कस्मात् बिभेति इति प्रश्ने कृते उत्तरं भवति चोरात् बिभेति। अत्र चोरशब्दस्य पञ्चमीविभक्तिः दृश्यते।
माता शिशुम् आपद्भ्यः रक्षति, माता सदापि रक्षति, शिशुम् आपद्भ्यः रक्षति। अत्र आपद्भ्यः इति पञ्चमी विभक्तेः प्रयोगः कृतः। दैत्येभ्यः त्रायते हरिः, हरिः सदापि अस्मान् दैत्येभ्यः त्रायते। केभ्यः? दैत्येभ्यः, दुष्टेभ्यः सः त्रायते। अग्रिमं वाक्यं पश्यत। लोभात् क्रोधः प्रभवति, लोभात् कामः प्रजायते, कामात् क्रोधोऽभिजायते इति प्रसिद्धं वाक्यमस्ति। एवम् अत्र सर्वत्र भवन्तः पश्यन्तु, कश्चन विशिष्टः नियमः अस्ति, कुत्र पञ्चमीविभक्तेः प्रयोगः कर्तव्यः इति तमनुसृत्य अत्र उदाहरणानि मया दत्तानि। अग्रिमं नियमं वयं पश्यामः। अन्य, इतर, आरात्, ऋते दिग्वाचकशब्दाः यदा भवन्ति तादृशानां पदानां योगे पञ्चमीविभक्तेः प्रयोगः भवेत्। उदाहरणानि पश्यत। भार्गवरामात् श्रीरामः अन्यः, अत्र भिन्नता अस्ति। भार्गवरामः अन्यः, श्रीरामः अन्यः। अतः अयं प्रयोगः अत्र दृश्यते। भार्गवरामात् श्रीरामः अन्यः। अर्जुनात् कार्तवीर्यार्जुनः इतरः, अत्र भिन्नता अस्ति। अर्जुनात् इति पञ्चमी विभक्तिः प्रयुक्ता। ग्रामात् आरात् वनमस्ति, ग्रामात् आरात् वनमस्ति। आरात् इत्यस्य प्रयोगात् ग्रामात् इति पञ्चमी विभक्तिः अत्र भवेत्। संस्कृतात् ऋते, संस्कृतेरवगमनं दुस्साध्यं, बहु स्पष्टं सत्यमपि अस्ति। संस्कृतात् ऋते, संस्कृतेः अवगमनं कठिनं भवति, दुस्साध्यमेव। अत्र संस्कृतात् ऋते इति पञ्चमीविभक्त्याः प्रयोगः अस्ति। सरितः उत्तरः पर्वतः, सरितः उत्तरदिशायाम् इत्यस्मिन् अर्थे सरितः इति पञ्चमीविभक्त्याः प्रयोगः कृतः। वैशाखात् पूर्वः चैत्रः, वैशाखात् पूर्वः भवति चैत्रमासः। अत्रापि पूर्वः इति शब्दस्य प्रयोगकारणात् वैशाखात् इति पञ्चमीविभक्त्याः प्रयोगः कृतः। पुनश्च चतुर्थं नियमं पश्यत। स्मरत। विना, बहिः, प्राक्, अन्तिकं, दूरम्, आरभ्य इत्येषां पदानां योगेऽपि पञ्चमी विभक्तिः प्रयोक्तव्या इति अयं कश्चन नियमः सदापि स्मर्तव्यः। जलात् विना जीवनं नास्ति। विना इत्यस्य प्रयोगे द्वितीया विभक्तिः अपि भवति, तृतीया विभक्तिरपि भवति, एवं पञ्चमी विभक्तिः अपि भवेत्। अत्र उदाहरणमस्ति। जलात् विना जीवनं नास्ति। मन्दिरात् बहिः भक्ताः सन्ति, बहिः प्रदेशे भक्ताः सन्ति। कस्मात्? मन्दिरात् बहिः भक्ताः सन्ति। मन्दिरात् इति पञ्चमीविभक्त्याः प्रयोगः। भोजनात् प्राक् हस्तौ प्रक्षालय, प्राक् इति विशिष्टं पदं प्रयुक्तम्, अतः पञ्चमी विभक्तिः अत्र भवेत् भोजनशब्दस्य। अस्तु, अत्र चतुर्थम् उदाहरणं पश्यत। नगरात् अन्तिकं वनम् आसीत्। नगरात् अन्तिकम्, अन्तिकं नाम समीपम् इत्यर्थः। नगरात् समीपं वनम् आसीत्। अत्र पश्यन्तु। विद्यालयात् दूरं मम गृहं वर्तते। विद्यालयात् दूरं वर्तते मम गृहम्। अत्र विद्यालयशब्दस्य का विभक्तिः भवेत् इत्युक्ते पञ्चमी विभक्तिः। किमर्थं? दूरम् इति पदस्य प्रयोगात्। तत्र विद्यालयपदेन दूरम् इति पदस्य सम्बन्धः अस्ति। तस्मात् अत्र पञ्चमी विभक्तिः प्रयोक्तव्या।
अन्तिमम् उदाहरणं पश्यत। शैशवात् आरभ्य सः अन्धः। आरभ्य इति विशिष्टं पदमत्र आगतमस्ति वाक्ये। अतः वयं जागरूकाः भवेम पञ्चमीविभक्त्याः उपयोगं कर्तुम्। अत्र शैशवात् आरभ्य सः अन्धः। एवं सामान्यतः सम्भाषणावसरे वयं भिन्नभिन्नविभक्तीनाम् उपयोगं कुर्मः। तदवसरे अस्माभिः केचन नियमाः स्मर्तव्याः भवन्ति। विशेषतः पञ्चमी विभक्तेः उपयोगार्थम् अत्र मया केचन नियमाः उक्ताः सन्ति। तान् नियमान् स्मृत्वा भवन्तः अपि शुद्धं संस्कृतं वक्तुं, संस्कृतेन सम्भाषणं कर्तुं प्रयत्नं कुर्वन्तु। सदापि स्मरन्तु, अस्माकं मन्त्रः एवमेव भवेत्। वदामि संस्कृतं, नमामि भारतम्। धन्यवादः। पुनः षष्ठीविभक्त्याः उपयोगं प्रयोगं ज्ञातुम् अग्रिमे वधौ पुनः मिलाम। तावत्पर्यन्तं शुभमस्तु।